वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। अस्माभिः रघुवंशस्य प्रथमः सर्गः सम्यक्तया अधीतः। तस्य संक्षिप्त समरी अहं निमेषेषु वदामि। कालिदासेन मङ्गलाचरणं कृतं। पार्वती परमेश्वरौ अहं वन्दे इति उक्तं। नमस्क्रिया मङ्गलाचरणं तेन कृतं। ततः स्वसामर्थ्याभावेपि अहं यद्यपि अहं मतिमन्दः अथवा मम मत्याः बुद्धेः विषयः अल्पः, तथापि अहम् अस्य वर्णनं कर्तुम् इच्छामि, यतोहि अहं कवियशः प्रार्थी वर्ते इति तेन चिन्तनं कृतं। ततः पूर्वकवीनाम् उपस्मारकं तैः प्रदत्तं। पूर्वसूरिभिः एतत् कार्यं कृतमस्ति इति कृत्वा रघुवंशं मम कृते सरलं भविष्यति इति उक्तं। ततः राज्ञां वर्णनं कालिदासेन कृतः। ततः मनोः वंशे दिलीपः उत्पन्नः जातः। सः चक्रवर्ती सम्राट् कथम् आसीत् इति 30 श्लोकपर्यन्तं दिलीपस्य वर्णनम् अस्माभिः दृष्टम्। ततः अनन्तरं तस्य पत्नी या सुदक्षिणा, तस्य नाम कथं सार्थकं, कीदृशी सा आसीत्, तत्सर्वं चिन्तनम् अभूत्। ततः अनन्तरं ते उभावपि दुःखितौ सन्तानाभावात्। अतः राजा दिलीपः सुदक्षिणा च राज्यभारं मन्त्रीषु निक्षिप्य ते वसिष्ठाश्रमं प्रति अधुना गच्छन्ति। गच्छन्तः काले वातावरणं कथमस्ति, कथं ते गच्छन्ति, तयोः रथः ध्वनिं कीदृशं करोति, अन्यवन्यजनाः वन्यप्राणिनः कथं तेषां स्वागतं कुर्वन्ति इत्यादिकं वर्णनम् अभूत्। आश्रमं गच्छन्ति, वसिष्ठं मिलन्ति। वसिष्ठः कुलगुरुवसिष्ठः प्रश्नमपि पृच्छति, सर्वं कुशलं न वा। राजा दिलीपः अपि वदति, मम राज्ये तु सर्वं कुशलं, किन्तु अधुना पुत्रः नास्ति इति कृत्वा अहं तु दुःखी, किन्तु मम पितरः अपि सम्यक्तया पिण्डम् इत्यादिकं न खादन्ति, जलमपि ते सम्यक्तया पितुं नार्हन्ति इति तत्सर्वं सूचितं। ततः वसिष्ठः ध्याने मग्नः भवति, कारणान्वेषं करोति, किमर्थम् अयं पुत्रं न प्राप्नोति इति। तज्ज्ञायते एकदा दिलीपः स्वर्गं प्रति गतवान्। आगच्छन् काले अनवधानात् कामधेनोः प्रदक्षिणां न कृतवान् इति कृत्वा क्रुद्धा कोपिता सा कामधेनु दिलीपं शापं प्रदत्तवती, यत् यावत् भवान् मम पुत्र्याः आराधनं न करिष्यति तावत् पुत्रप्राप्तिर्तव न भविष्यति इति। तत् दिलीपेन तत् कारणं नावगतं, यतोहि तत्र गङ्गायां दिग्गजाः स्नानं कुर्वन्तः ध्वनिं कुर्वन्तः आसन् इति कृत्वा तत् कारणं तत् शापम् अयं दिलीपः न श्रुतवान्, तस्य सारथी अपि न श्रुतवान्। सः गृहं प्रति आगच्छति इति तत्र उक्तं। कुलगुरुवसिष्ठेन ध्यानेन एतत् सर्वम् अवगतं। ततः अनन्तरं एतत् कारणं सः दिलीपं बोधयति, एतत् अभूत् इति कृत्वा भवान् पुत्रं न प्राप्तुम् अर्हति। तत् निवारणं कथं कुर्मः इति चेत् तस्याः पुत्र्याः उपासनं यदि करोति चेत् तव अपि पुत्रप्राप्तिर्भविष्यति इति उक्तम्। अधुना नन्दिन्याः उपासना कर्तव्या इति कृत्वा दिलीपः सुदक्षिणा च सज्जः। द्वयोः किं कर्तव्यम् अस्ति, दिलीपेन किं कर्तव्यं, यदा सा गौ उत्तिष्ठति तदा भवान् अपि उत्तिष्ठतु, यदा सा प्रस्थानं करोति तदा दिलीपः भवान् अपि प्रस्थानं करोतु, यदा सा पीतं जलं पिबति तदा भवान् अपि पिबतु खादतु इति सर्वम् उक्तं। सुदक्षिणया किं कर्तव्यं तदपि उक्तमासीत्। वसिष्ठाश्रमस्य सीमा या वर्तते, सीमापर्यन्तं सुदक्षिणया गन्तव्यम् इति तत्र उक्तमासीत्। एतत् सर्वम् अभूत्।
तस्मिन् दिने दिलीपः वसिष्ठाश्रमस्य एकस्मिन् प्रकोष्ठे कुटीरे सः निशां निनाय सः रात्रिम उन्होंने पास की। हाँ, तो यहाँ तक पहला सर्ग समाप्त हुआ। अभी उसके बाद क्या क्या होता है, दूसरे सर्ग में क्या क्या होता है, उसके बारे में थोड़ा सा हम देखते हैं। अस्य सर्गस्य नाम अस्ति नंदिनी वरप्रदानम। नंदिनी अंततो गत्वा किं करिष्यति, राज्ञे दिलीपाय वरं प्रदास्यति। गतसर्गे अस्माभिः एतत् सर्वं दृष्टमेव। अन्तिमे सः निशां निनाय रात्रिं यापयामास। कुत्र? वसिष्ठाश्रमम्। अस्मिन् नूतने सर्गे, द्वितीये सर्गे किं भविष्यति? 75 वर्सेस् वर्तन्ते। अप टू 74 देर विल बी उपजाति वृत्तम। ततः सर्गान्ते पुनः मालिनी वृत्तं भविष्यति। मम गतकक्षायां मया उक्तं महाकाव्यस्य लक्षणं यत् भवति तत्र उक्तमेव। सम्पूर्ण सर्गः एकेन वृत्तेन उपनिबद्धः भवेत्। अन्ततो गत्वा अन्तिमः श्लोकः भिन्नः भवेत्। कस्मात्? श्रव्यकाव्यं खलु एतत्। श्रवणे यदि भिन्नः श्लोकः आगच्छति तदा ज्ञायते, ओ अधुना इदम् अयं सर्गः समाप्तः इति कृत्वा सम्पूर्णः सर्गः एकस्मिन् वृत्ते अन्ततो गत्वा भिन्नं वृत्तम् इति। तदेव अत्रापि अस्ति। अधुना उपजातिवृत्तं वयं पठिष्यामः। मालिनी अपि सर्गान्ते वर्तते। अस्तु, अधुना साक्षात् आरम्भं कुर्मः। प्रथमः एव श्लोकः अयं वर्तते। अथ प्रजानाम् अधिपप्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनु मृषेर्मुमोच। यशोधनो धेनु मृषेर्मुमोच। उपजातिवृत्तमस्ति, तस्य विषये अहं प्रथमं श्लोकं समापयामि। ततः अनन्तरं उपजातिवृत्तस्य विषये अपि वदिष्यामि। अन्वयं पश्यन्तु। अथ नाम गतसर्गे यद्यद् अभूत्, यथा दिलीपः निशां निनाय, he passed that night, and then what happened in next day, means now what happens? Atha yashodhanah. Yashodhana is the adjective of Raja Dilipah. Now let's understand main kriyapada. What is main kriyapada? Mumocha. He released. Muktam kritavan iti artah. Kam mukta kritavan इति प्रश्नश्चेत् उत्तरमपि अन्वये एव लप्स्यते अथवा श्लोके एव लप्स्यते। भवन्तः अन्वेषणं कुर्वन्तु। दिलीपः मुमोच, he released. काम मुमोच? धेनुं मुमोच, गां मुमोच, नन्दिनीं मुमोच इति उत्तरमस्ति। अस्तु, कस्य धेनोः अथवा कस्य धेनुं मुमोच? कस्य आसीत् सा धेनु? ऋषेः धेनुं मुमोच। किमर्थं मुमोच? किं कारणमासीत्? उच्यते वनाय मुमोच, वनं गन्तुं मुमोच इति अर्थः। एतत् सर्वं स्पष्टं। कः मुमोच? राजा दिलीपः मुमोचः। कथमस्ति सः राजा? यशोधनः। यशः एव धनः यस्य, टू whom his fame was a treasure. Yashah, fame, and dhanah means treasure. So a person for whom dhanam
itself is treasure. Yashah itself is treasure. So Yashodhanah. Again, Kidrushah Raja Dilipah. Agrimam Visheshanam asti. Prajanam Adhipaha. One who is protector of Praja. Adhipaha. One who is a king of Praja. That way we can say. The Lord of men. This way Kali translates. Okay. Kasmin samaye sah mumocha. Samayah kaha asit. Kasmin kale sah mumocha. Iti chet prabhate sah ऋषेः धेनुं मुमुच. पुनः कीदृशीम् आसीत् सा धेनु उच्यते जाया प्रतिग्राहित गंधमाल्याम. दिस इज द एडजेक्टिव ऑफ धेनु. कीदृशी धेनु? जाया. जाया इत्यस्य अर्थः भवति पत्नी. पत्नी नाम सुदक्षिणा. सुदक्षिणया किं कृतवान् सः? सुदक्षिणया सह धेनुं गंधं च माल्यं च अथवा माला च अर्पितवान्. सः स्वयं न कृतवान् किन्तु पत्नी द्वारा सः धेनुं पूजितवान् इति अर्थः. ग्राहितवान् नाम ही मेड हर टू डू पूजा एक्सेट्रा ऑफ नंदिनी बाय सुदक्षिणा. दैट इज द मीनिंग ऑफ जाया. सुदक्षिणया प्रतिग्राहित गंधम च माल्यम च अथवा माला च. दैट बिकम्स जाया प्रतिग्राहित गंध माल्या. वन हु इज endowed with or worshipped with gandham and mala. That one is dhenu. So this is the adjective of dhenu. Nandini. How she is? गंध माल्य युक्ता इति अर्थः. इतोपि कीदृशीं सा? पीत प्रतिबद्ध वत्साम. प्रतिबद्ध. बद्धः नाम टाइड अप. यस्याः वत्सः प्रतिबद्धः अस्ति. कदा प्रतिबद्धः अस्ति? दुग्धः पीतवान् सः वत्सः. वत्सः दुग्धं पीतवान्. दुग्धपानानन्तरं तस्य किं कृतं? बन्धनं कृतं. Now what Dilipa did? He allowed her calf to drink a milk of that Nandini, and when he was fulfilled, he just took that vatsa and he tied up in ashrama itself. And now he was that cow was released by him. That is the whole, just this shloka just explaining that Raja Dilipa released that cow and they both were ready to go for forest. That is the idea. So now see word by word, everything is clear. After that, Yashodhanah Raja Dilipah Prajanam Adhipah. This is the adjective of Raja Dilipa. Kasmin kale prabhati. Jaya pratigrahita gandhamalyam. That cow, one who is worshipped by Sudakshina with gandha and garlands, etc. And again, which kind of cow? Pita pratibadda vatsam, whose vatsa, calf, was pratibadda, was tied up after having his milk, etc. Then ऋषेः धेनुः संबंधः अस्ति. षष्ठी विभक्ति उपयुक्ता. कस्य धेनुः? ऋषेः धेनुः. कुत्र? मुमोच. कस्मै मुमोच? वनाय, वनं गन्तुं मुमोच इत्यर्थः. अधुना सि मल्लिनाथ तस्य संजीवनी टीकायां किं वदति? अथ नाम निशानयनानन्तरं, निशायाः अनन्तरं, यदा सः when he passed that निशा, ततः यशोधनः. यशोधनः नाम कीर्तिवान् इति अर्थः. प्रजानाम् अधिपः. अस्य कः अर्थः? प्रजायाः ईश्वरः इति अर्थः प्रतिपाद्यते. प्रजेश्वरः. प्रभाते. प्रभाते नाम प्रातः काले इति अर्थः. अधुना एतावता अस्माभिः दृष्टम्. अग्रिमं विशेषणम् अस्ति जाया प्रतिग्राहित गन्धमाल्याम्. अधुना एतत् समस्तपदमस्ति.
तस्य विग्रहः कथं कर्तव्य समासप्रकरणे तत्सर्वं ज्ञायते। उच्यते जाया इत्यस्य जायया तृतीया विभक्ति, बाय सुदक्षिणा, बाय वाइफ, प्रतिग्राहयित्र्या, so one who has offered garland and gandha through his wife, right, that person. Pratigrahite svikarite, when that puja, that worship was received by Kamadhenu, svikarite gandhamalye, yaya, one who has accepted that puja etc., that kind of cow is called jaya pratigrahita gandhamalya. This is the adjective of cow. Tam tam kamadhenum tam nandinim सह मुमोच, that is the main sentence. So tam तथा उक्ताम जाया प्रतिग्राहित गंधमाल्यां नंदिनीं मुमोच इति एकं विशेषणम् अस्माभिः पठितम्। अग्रिमम् अस्ति पीत प्रतिबद्ध वत्साम्। अस्य कः अर्थः उच्यते? पीतं पानम् अस्य अस्या अस्य अस्ति इति पीतः। पानं यस्य कृते वर्तते सः वत्सः, पीतवान्, सः किं कृतवान्? पीतवान्। अर्षादिभ्यो अच् प्रत्ययः, अत्र तु ग्रामेटिकल पॉइंट इज देयर, सो अच् प्रत्यय हैपन्स अलोंग विथ अर्षादिगण। ततः पीता गावः भुक्ता ब्राह्मणा इति महाभाष्यापि तस्य प्रयोगः दृश्यते। अर्थः कः? पीतः, सः पीतवान्, दुग्धं पीतवान् वत्सः। ततः अनन्तरं प्रतिबद्धः वत्सः यस्याः, यस्याः नन्दिन्याः वत्सः प्रतिबद्धः अस्ति, प्रतिबद्धः अस्ति, तस्य बन्धनं कृतम् अस्ति। तां पीतप्रतिबद्धवत्सां कामधेनुं ऋषेः धेनुं वनाय मुमोच। अत्र वनाय, अधुना किं कुर्वन्तु, अस्माभिः कारकप्रकरणं सम्यक्तया अधीतं। तस्य समरी यद् आसीत्, प्रत्येकं सूत्रं यद् आसीत् तस्य कृते एक PDF शेयर कृतम् आसीत्। तत्र केवल सूत्राणि सन्ति, उदाहरणानि सन्ति। तस्य प्रिंट आउट स्वीकुर्वन्तु, तत् अग्रे पुरतः स्थापयन्तु। यदा कुत्रापि सूत्रम् आगच्छति तत् सर्वं ज्ञातव्यं भवेत्। अत्र एकं क्रियार्थोपपद इति सूत्रं यद् लभते, चतुर्थी विभक्तिं पश्यन्तु, तत्र एतत् सूत्रं लप्स्यते। तस्य तत्र कः अर्थः प्रतिपादितः मया, अधुना अत्र कथम् उपयोगी अस्ति तद् भवतां गृहकार्यं भविष्यति। भवन्तः पश्यन्तु, अधुना अत्र वनाय चतुर्थी विभक्ति कृता, कस्मिन् अर्थे तत्र चतुर्थी विभक्ति अस्ति तद् ज्ञातव्यं। तत्र उच्यते क्रियार्थोपपदस्य, तत्र सूत्रं लप्स्यते, एक नाम एकास्यै क्रियायै अन्या क्रिया यदा क्रियते तदा तादृशः प्रयोगः भवति। वनं गन्तुम् अस्य यदि अस्य पदस्य कृते यदि अपरं पदम् उपयोक्तव्यं चेत् वनाय इति कर्तुं शक्यते। तत् पश्यन्तु, वनाय मुमोच, वनं गन्तुं मुमोच इत्यर्थः। एतत् सर्वम् एतावता श्लोकः समाप्तः। श्लोकस्य अर्थः समाप्तः। आधिक्येन उच्यते जायापद सामर्थ्यात्। किमर्थं जाया एव उक्तवान्? अत्र एक्चुअली भार्या प्रतिग्राहित गन्धमाल्याम् इति अपि वक्तुम् अर्हति कालिदासः। कान्ता प्रतिग्राहित गन्धमाल्याम् इति अपि वक्तुम् अर्हति। छन्द नाम छन्दस्य अपि पूर्तिः भवति एव। किमर्थं जाया इति शब्दं सः उपयुक्तवान् इति एतस्मिन् विषये मल्लिनाथः किञ्चित् चिन्तयति। सः वदति जायापद सामर्थ्यात्, जायापदस्य उपयोगः कृतवान्, तेन किं भवति? सुदक्षिणायाः पुत्रजनन योग्यत्वम् अनुसन्धेयम्। सा अधुना पुत्रम् इच्छति खलु। जाया इति शब्देन कान्ता इत्यस्य भिन्नः अर्थः, भार्या इत्यस्य भिन्नः अर्थः, किन्तु जाया कदा भवति? जाया तदा एव भवति तदा यदा सा पुत्रं जनयति, यदा सः पुत्रम् अर्पयति पत्यै, तदा एव सा जाया कथ्यते। अधुना एषा अपि पुत्रवती भविष्यति।
इति कृत्वा अत्र जाया इति पदम् उपयुक्तम् इति सूक्ष्मांशः वर्तते। तथा हि श्रुतिः, तस्य कृते श्रुतिः अपि अस्ति, पतिर्जायां प्रविशति, हस्बैंड itself enters into wife, and garbah bhutva iha mataram, he enters by becoming a garbha, he enters into that woman, or laterally she is called mother only. Tasyam punar नव भूत्वा दशमे मासी jayate, he himself takes birth on 10th month. So that is the idea. My husband itself is going to born again in the form of son. Tad jaya bhavati, that lady is called Jaya. Yad asyam jayate punah, in which that husband takes a birth. So that lady is called Jaya. That's how he is using Jaya shabda, not Kanta, not Bharya, not Ladana, etc. Right? So this was the idea. Yashodhanah ityanena putravatta कीर्ति लोभात राजानर्हे किम् अस्ति, राजानर्हे गोरक्षणे प्रवृत्तः इति गम्यते। अत्र यशोधनः नाम सः पुत्रवान् भविष्यति, पुत्रवत्ता, तेन तस्य कीर्ति, तस्य पुत्रः अपि तादृशः एव भविष्यति, तेन पुत्रेण सह लब्धकीर्तिः भविष्यति, अतः सः गोरक्षणे प्रवृत्तः, गोरक्षणेन एव पुत्र प्राप्तिर्भविष्यति इति आइडिया, इति विचारः। अधुना अस्मिन् सर्गे आसर्गम् एकमेव वृत्तमस्ति, उपजातिवृत्ति, तस्य लक्षणम् अत्र प्रतिपाद्यते। अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः। अधुना उपजाति नाम किं? यदा वृत्तद्वयस्य मिश्रणं भवति तस्य नाम उपजाति इति। अधुना अत्र अस्मिन् श्लोके वस्तुतः वृत्तद्वयम् अपेक्षते, तदा एव तस्य उपजाति इति नाम। कथं भवति तस्य कृते? अहं वृत्तत्रयं प्रतिपादयामि, भवताम् एतदपि गृहकार्यं भविष्यति। कथम् अत्र इन्द्रवज्रा उपेन्द्रवज्रा अस्ति तद् अवगन्तव्यं। प्रथमं वृत्तम् अवगच्छन्तु। इन्द्रवज्रा इति नाम प्रसिद्धं वर्तते, तस्य लक्षणम् एवम् अस्ति, स्यादिन्द्रवज्रा यदि तौ जगौगः, स्यादिन्द्रवज्रा यदि तौ जगौगः इति। इदम् अस्ति लक्षणं, वृत्तस्य लक्षणम्। इन्द्रवज्रा नाम किं? यदि तत्र तौ नाम तगन् वर्तते, तगणद्वयं वर्तते, जगण वर्तते, गौ इत्यस्य ग गुरु अक्षरद्वयं भवति। अधुना यगन् तगन् किम् अस्ति एतस्मिन् विषये आधिक्येन ज्ञातव्यं चेत् मया कदाचित् मराठी भाषया एतद् वीडियो कृतं वर्तते, न जाने, मराठी भाषया एव वर्तते। यदा अवसरः लप्स्यते तदा छन्दस् विषये अपि अहं कदाचित् कक्षां स्वीकरिष्यामि। एक सरलं वर्तते, यगण रगन तगन नगन भगन जगन सगन and magana, these are some ganas samuha. So how to understand yagana? Whenever you see laghu akshara, adi akshara laghu, then that is called yagana. So there would be first akshara will be laghu, and then next two will be guru, so that will be called as yagana. Ragana is known as madhya laghu, madhyakshara will be laghu, that is ragana. Tagana antimaha aksharam would be laghu, antalaghu taganaha, and sarvalaghu naganaha, all letters will be laghu, that is called nagana. So this is how all vrittas go. We need to understand here Indravajra now. How to understand? There are two tagana. Now what is the lakshana of tagana? Guru, guru, laghu. So now there should be two tagana
and it should start with guru, guru, laghu, guru, guru, laghu. Now understand this akshara, is it short or long? First one. Long. Long. So one long akshara is there. Di is looks like Short. Laghu. but it is guru. Why? Because in front of that letter there is a sanyoga. So it also becomes guru. Okay. Now dra is, Laghu. it is laghu. So guru, guru, laghu. One tagana we got. Next tagana, again there should be tagana. Now va, it looks like laghu, short, but it is actually guru. Why? Because it is followed by sanyukta akshara. If there is a sanyukta akshara in front of rasvaswara, it becomes guru. Sanyoge guru iti uchyate. So guru and jra is always guru. A is there and ya is Laghu. ya. So again guru, guru, laghu, guru, guru, laghu, guru, guru, laghu. This was match. Then there is a jagana. Jagana means what? Yatra madhya guruhu bhavati. Sah jagana. Now he understand here. Di is short. Tau is guru. And ja is short. So it is jagana. So tagana, tagana, jagana. And ultimately, lastly, there should be two guru. So now here also you see. Gau, gaha. Gau is guru. Gaha is also guru. Why? Because it is preceded by visarga. It is followed by. So I have a question. In Syadendra, Di is taken as guru because there is a sanyoga, sanyukta varna in front of Di. in front of Di, that is Sya. Front means आगे वाला ना. Coming next one. So Indra jo hai, that is a law. Okay. So Di becomes Dittauja hai. Ji. In Dittauja, Tau is guru. So then why is Di taken as Laghu? No, it is guru. Laghu, guru, laghu. Right. So Exception है लघु गुरु लघु. So लघु गुरु लघु is applicable here. है कि नहीं? और लास्ट में दो गुरु होने चाहिए, तो यहाँ भी गुरु है, यहाँ भी गुरु है कि नहीं? तो ये वाले लक्षण यहाँ एप्लीकेबल है. देखो गुरु गुरु लघु, गुरु गुरु लघु, लघु गुरु लघु and guru guru. So this is how this shloka, whatever shloka we have seen, some quarters will be endowed with this Indra Vajra. Indra Vajra will be there. There is another shloka regarding this. So let's No, see. but in the previous one, you have made those symbols for Guru and Laghu. So how do we know? I mean, like you told me, but otherwise I'll be looking at it. I won't know whether it is Laghu or Guru. So S-I. This one is Guru one, Guru, Guru, and this one short, Laghu. This is the sign. Okay. So now you have to apply this all chinnas or this lakshana into shlokas. So now this is famous shloka you can apply. First one is Guru. I don't know. So all dirgha swara, long vowels are called Guru. Plus, if there is a short vowel and if you see Sanyukta Varna in front of that, that will also called like this. Dra, there is a Sanyukta Varna, that's how Di becomes Guru. Okay. So following that, not in front. What you mean is following the Bhi. If there is a Dirgha Swara, then you should use, then you consider that Dirgha. Correct. Is it right? Like na is look like a joint with dra, but actually when we pronounce it will going with the previous D. Correct. In, right? जी, तो इसलिए वो दीर्घ बन जाएगा, ऐसा समझ लीजिएगा फिलहाल. हाँ, और दीर्घ कैसे जाने और गुरु कैसे जाने? तो जिसके अंत में विसर्ग है या जिसके ऊपर अनुस्वार है उसको भी क्या कहते हैं? गुरु कहते हैं.
तो ये गुरु के कुछ लक्षण हैं। संयोगे गुरु, दीर्घ गुरु इति। तो यहाँ दीर्घ स्वर यदि दिख रहे हैं तो उसको गुरु कहेंगे। सो लो, ए ऐ ओ औ, आ ई उ र, वो सारे के सारे दीर्घ वॉवल्स कैसे कहेंगे? गुरु कहलाएंगे। तो गुरु, गुरु भी ह्रस्व। सो गुरु गुरु लघु। देन तो वी हैव टू सेपरेट थ्री लेटर्स। ओके, तो नेक्स्ट है रा, गुरु। मम, यहाँ अनुस्वार के साथ होने के कारण गुरु कहलाएगा। और अगला आगे का है, यहाँ ये वाला दिख नहीं रहा है, मुझे कलर करना भूल गया शायद मैं। लघु गुरु लघु ऐसा होना चाहिए। तो यहाँ रुके थे हम न से। न कैसा है? लघु है। अभी लघु दिख रहा है लेकिन आगे संयोग होने के कारण, संयुक्त वर्ण होने के कारण ये दीर्घ हो गया। और ग तो शॉर्ट ही है, तो लघु गुरु लघु एप्लीकेबल है। उसके बाद धी ऑलरेडी गुरु है। और रम, यहाँ म इसके साथ ही आ जाएगा, इसलिए ये क्या कहलाएगा? गुरु कहलाएगा, रम। सो लघु गुरु, गुरु गुरु लघु, गुरु गुरु लघु, लघु गुरु लघु एंड गुरु गुरु। So that is called Sadindra Vajra. Naam Indra Vajra Syat. This is called Indra Vajra. So this is how first shloka you need to understand. And there is next one. So it should have like 4 words, 4 padas. I don't know how. Now what happens, you know, in shlokas, sometimes whole shloka is composed in one vritta. Like for example, whatever shloka, lokabhiramam ranarangadhiram, that shloka, whole shloka is in Indra Vajra. But sometimes they just mixed up. So अभी जो हम पूरा रघुवंश का दूसरा सर्ग देख रहे हैं ना, उसमें 2 वृत्तों में ये चलेगा, इंद्र वज्रा प्लस उपेंद्र वज्रा, इंद्र वज्रा प्लस उपेंद्र वज्रा। हर एक श्लोक में यहाँ क्वार्टर यहाँ वहाँ होंगे उनके, कोई क्वार्टर उपेंद्र वज्रा का होगा, कोई इंद्र वज्रा का होगा। तो उसको ही उपजाति बोलते हैं। जब मिक्सअप 2 वृत्त यदि मिक्सअप है तो उसको उपजाति कहते हैं, है ना? What when you say quarter, what is a quarter? पाद, one पाद of. So in the lokabhiramam ranarangadhiram, which that whole thing is one pada. One pada. And each pada in that particular shloka, each pada is endowed with Indra Vajra Vritta. For example, so like, in Indra Vajra, there is Chatushpad slok. Every shloka will have 4 quarters. Correct? तो वो लक्षण आपको हर एक क्वार्टर में लगाना है। स्यादींद्र वज्रा, यदि तौ जगौ गह, ऐसा वाला, ये वाला लक्षण हर एक पाद में घटेगा। अभी यही लक्षण हर एक पाद में आपको अप्लाई करना है, ठीक है? This is lot of logic. Yeah, that's how, you know, it becomes very easy to compose a shloka in particular. If we don't know that halant ma is going like anuswar on ra, then we will think it's halant ma, that's why it's lagu. It looks like lagu, but it is not. Yes. Ji. But it's actually it's a anuswar, right? It becomes anuswar if it is you know, उसके सामने यदि दूसरा कोई वर्ण आ जाता है तो। ओके, उपेंद्र वज्रा को हम 1 मिनट में समझ लेते हैं। वैसा ही है, थोड़ा सा लक्षण उन्होंने बदल कर दिया। उपेंद्र वज्रा जत जास्ततो गौ। तो ये वाला नीचे वाला यदि समझ में आ जाता है तो आपको यहाँ क्या क्या समझ लेना है। एक कहाँ मिलता है आपको वो ढूंढना है। लघु गुरु लघु, मध्य गुरु कौन सा होता है? जगन। तो एक जगन, दूसरा वाला दूसरा तगन होना चाहिए। तगन में क्या होता है? गुरु गुरु लघु, है ना? तो गुरु गुरु लघु है। उसके बाद फिर से ज मतलब फिर से जगन, तो लघु गुरु लघु। जगन तगन जगन प्लस 2 गुरु है, ठीक है? 2 गुरु, तो गुरु गुरु लक्षण से क्लियर हो जाता है। उपेंद्र वज्रा, उपेंद्र वज्रा, जत जह जत जाह, जगन चाहिए, तगन चाहिए, फिर से जगन चाहिए,
ततः देयर आफ्टर देयर शुड बी तौ गौ, मतलब वहाँ दो गो दीर्घ स्वर होने चाहिए, दीर्घाक्षर होने चाहिए, ऐसा उनका कहना है। उदाहरण देखते उसके लिए।